श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अमृतफलावलिशतकं श्रीवेङ्कटेशचरणो शिरसि करोमि स्मिताब्जसुहृदौ तौ। पृथुतरमपि भवजलधिं पिबीतितरां यत्परागपरमाणुः। व्यत्यस्तचरणकमलां विनिहितभुजयुगलमित्रजानुयुगां विलसितरताङ्गशङ्खां व्यक्तिमुपासे विरुद्धजातिमतीं। श्रितघटिकाचलशृङ्गं शीतलकरुणातरङ्गितापाङ्गं मनसि ममोल्लसदङ्गं वस्तुमः किमपि वाससापिङ्गं। कलितदनुतनयभङ्गं करकमलाभरण वारिजरताङ्गं कृतघटिकाचलसङ्गं किमपि महोजयति केतनविहङ्गं। सर्वरसगन्धभरितं सङ्गतमेकमपि सकलशाखासु अमृतफलमखिल पुंसामास्वाद्यं चित्रमस्ति घटिकाद्रौ। आरण्यकाप्तवाक्यैरवगम्यो ग्राम्यजनदृशामपदं स्फुरति घटिकाचलाग्रे पुरुषमृगः कोऽपि पुण्य कृदुपेयः। महति घटिकाद्रिविषये महता स्नेहेन निर्मलदशायां देदीप्यते स्थिरोऽयं दिव्यैर्मुनिभिः प्रवर्तितो दीपः। मुष्णं स्तमो जनानां मूर्धनि घटिकाचलस्य सम्भूतः। आलोकतोऽखिलार्थानधिगमयति नित्यमच्युते दीपः। रस्यं सुकृदुपसेव्यं लभ्यमपत्य सह मसहितममोघं त्वरितं हरति भवर्तिं शुद्धं घटिकाद्रिमौलिजं मूलम्। स्थिरशोकशल्यहरणं जगतां मिञ्छिन्न कुशलसन्धानं सञ्जीवनमपि घटिकाशैलजमूलं करोति सारूप्यम्। अतिबलभवाहि दष्टान् अभिलाष विषाग्रिमूर्च्छनानाष्टान् घटिकाशिखरि नरेन्द्रो घटयान्त्यसुभिः कटाक्षमात्रेण। चोरं स्वतश्च्युतं मां स्वामीं घटिकाद्रिपो विचिन्वानः दृष्ट्वा कृतोऽप्युपायात् द्रुप्तमबध्नात् दयागुणेन दृढं। विमलक विसेव्यमाना विलसति सन्निहित शङ्खचक्राब्जा कापि घटिकाद्रिशिखरे करुणारसपूरनिर्भरा सरसी। निर्मुक्तभोगशुद्धा नित्यमहीनान् वहन् निजासक्तान् भाति घटिकाद्रिशिखरे भद्रश्रीः कोऽपि परिमलः शाकी। करुणामृतरसवशैर्घटिकाचल घटितकालमेघनिजैः संसारणतरणि तप्तं सञ्जीवय विनतसस्य जालमिदं। विमलतरभक्तिपूरे व्यपगतपङ्के विकस्वराम्बुरुहे मानससरसि मुनीनां रमते घटिकाद्रिराजहंस भवान्। स्तम्भो हि विघ्नकारी संदृष्टो जगति सर्वकार्येषु दानवविदारणे ते तस्यैव हरे कथं नु साचिव्यं। देवत्वमागमात् ते सिद्धं तिर्यक्त्वमपि नरत्वेन सह दुष्टमद्य घटिकास्तवार सर्वात्मकस्य किमयुक्तं। पञ्चास्य एव हि त्वं प्रतितो भगवन् कथं सहस्रास्यः घटिकाद्रिपक्षपातिन् ख्यातोऽसि कथं च विश्वसाक्षीति। बहुदेशमल्पदेशादपि सिंहत्वाददस्थितं पुंस्त्वं मूर्तो तवात्र नृहरे मुख्यः को वा वगम्यतेन। पुंसूक्तपूर्वकैस्ते हि पुरुषत्वं मुख्यमेव ते विदितं। कथमिय मुख्या तस्मिन् घटते घटिकाद्रिमनुज मृगराजः। विदधति न भाग्यलक्ष्मी विरह विलासात् विकृतयो मनुजाः। श्रवणामृतेषु घटिकाशैलवनप्रियवाचस्सु ते श्रद्धां। कार्यं हिरण्यहरणं घटिकाचललुब्धं कंसहरणं वा अहरस्त्वमाश्रितानां हन्त किमखिलान्यनर्थजातानि। दोषा ममान्तरहिताः स्वामिन् घटिकेन्द्रतावकाश्च गुणाः। तदपि गुणैस्त्वदुपज्ञैः स्थाने हीनाश्रिता जिता दोषाः। पादाम्बुजेन लसता
प्रसृमरमधुना परार्द्य गन्धेन श्रयतां शमयसि घटिका शैलप विपरीतवासनाः सकलाः प्रगुणा परं प्रसादं प्राप्ता निपुणेन पदविदा ग्रथिता सुतरां त्वयैव घटिका नायकशोभेत सूक्तिहारलता सरससुमनोभिरामा साधु च संस्कारसंवृतोल्लासा समुपैति सूक्तिलतिका सङ्गादमृतफलतविः साफल्यं सत्पक्षपातसुभगं सन्मान ससरसिकम्बुजासक्तं भुवनाश्रयं विशुद्धं बुध्ये घटिकावनैकसं हंसं सुमनोरसकृतसङ्गं स्वर्णविशेषेण तोषितानङ्गं कमलालयान्तरङ्गं कलये घटिकाद्रिकल्पतरुभृङ्गं दुर्गति दुःखि चतीर्थान् दुष्करयोगान् विमुच्य सुखसेव्यां प्राज्ञाः प्रयान्ति नित्यां निभृतिं घटिकाद्रिभूपमालभ्य कलयन्ति नैव सन्तः का पुरुषद्वारि वारणा कदनं घटिका शिखरि मुकुन्दं कमपि निधिं सुलभमनवधिं लब्ध्वा मकरमयकूर्मरूपं वरशङ्खं पद्ममपि महापद्मं कुन्दमसितं मुकुन्दं को वा घटिकाद्रिनवनिधिं न भजेत् काञ्चनमये स्फुरन्तं कञ्चन घटिकामयि भृतः कटके कृष्णमणिमर्गरहितं के वा न विदन्ति कृत्स्रतः श्लाघ्यं संसारण सरणि पान्थास्ता पत्रयतरणि किरणसन्तापः आश्वसिता घटिकाद्रौ हरिचन्दनमेत्य शीतलच्छायां मुक्तं निर्जनबद्धं मूलं जगतां फलं च घटिकाद्रौ आकलयताद्भुतं महादाकण्ठं मनुजमानने सिंहं पश्यन्ति नयनहरिणाः स्पष्टं घटिकाद्रिलुब्धकं यावत् परिसरचरैस्तु तावत् पातकपतगैः पलायितं क्वापि विमलमणिहेमकटकं विलसितवनमालामुल्ल सन्मौलिं घटकाद्रिसुह्यदमीडे काञ्चनपीतांशुकावृतं प्रांशुं सब्दिः परिगतममलैः संश्रितसर्वसहं हिरण्यकृतं घटिकाद्रिपं सुमेरुं कलये सर्वोत्तरं सुरैः सेव्यं सरसमविप्लुतवेलं संवृतमणिराजसरसिजा शङ्खं गम्भीरममितममलं गाहे घटिकाचलेशकलशाब्दिं विगततमोग्रहमचलं वृद्धिक्षयरहितमनुदयास्तमयं विकसितमानसकमलं वीक्षे घटिकाद्रिविद्युमहो विमलं निरवधिकनित्यामहसा निर्मलमुक्तानुबन्धसुभगेन घटिकाद्रिमुकुटबाजामणिना मम मनसि वारितं तिमिरम् अविरलविसृमरसृणिना हरिमणिना सततमहितोज्ज्वल्यः घनकनक कल्पितोऽयं कटको घटिका महीभृतो भ्राति सुमनो भृतेन मधुना सुतरां मधुरेण शुद्धिगुणभाजा मम घटिकाचलजनुषा मानसनामा समुत्सुको भृङ्गः अनुतरमपि स्वमन्यानर्पयतः सततमाप्तुकामेन घटिकाचलप्रणयिना विपुलं विहितं हिरण्यदानमहो अननुगुणविषयी वीक्षामणिदं प्रथमां सरस्वती मुक्त्वा घटिकाचलप्रणयिना घटयति दृष्टिं गणानुरागमयीं दृश्येन दैवयोगाद्दिव्यन् महसाञ्चनाद्यतीतेन साधयति सिद्धिमखिलां सङ्गो घटिकाद्रियोगिपुरुषेण प्रबलैर्मेन्द्रियास्वैः परितुष्टो विषमविषयकान्तारे पदवीं मनोरथज्ञां प्राप्तो घटिकाद्रिपार्थसारथिना अतिवेल विलसितोर्मर भगाहवतामधोगमनहेतोः प्राप्तोऽस्मि भवपयोदेहे पारं घटिका नियामकेनाहं घटिकायदि गुणघटिता घटिकाचलचक्रिकल्पिता न स्युः भवकूपतो जलानां भव्यः को वा समुद्वरणहेतुः कलयन्ति ये स्वयात्रां घटिकाचलवैद्यकल्पितेन पता भवरोगतो चिरान्ते मुक्ताः स्नानं चरन्ति विरजायाम्
ददतो जगत्युदारान् स्वापेक्षितमर्तमर्तिनः प्राहु आददतः पुनरर्थानुक्ता घटिकाचलार्ति नोदाराः दाता हि लोके कोर्तान् स्वव्यतिरिक्तान् ददाति नात्मनां स्वोऽपि स्वं संश्रितोऽभ्यो दत्तो घटिकाद्रिनृहरिणा दात्रा हिंसितदानवकरिणे हृदयगृहाविहितबहुविहाराय विक्रमवते सपर्यां विदधे घटिकाद्रिवीरसिंहाय श्रुतिपारगाय विद्यासूतिगृहाय स्वधर्मनिराधाय स्वं सोचितं प्रदानं सुधियां घटिकाद्रिभूमिदेवाय महनीयवृत्तवर्णा महितान्वयवत्यलङ्कृता कृतिना सूक्तिसुतनुः प्रतेया शुद्धा घटिकाद्रिसुरवराय शुभा गाम्यो ददाति सातां गलदमित प्रेमधाराय सहितां घटिकाचलप्रणयिने घटते किं तस्य काञ्चितं नालं कलुषादिघटकवाक्ये शालितवैमुख्य कल्मष दिशन्ना पृथुगुणभृते मदीया स्पृहयति घटिकाचलप्रियाय वृषम् अविञ्चतान्यमथवा तूष्णीमाद्यं सुरश्चि पितृमुख्याः तत्किङ्करोऽर्पितोऽहं तच्चैर्घटिकाद्रिबुभुजे सचिवैः क्रुध्यन्तनर्तकं ये गोप्त्रे घटिका महीभृतो हरये मन्ये मन्दति यस्तान् माताङ्गानेव मदजुष कलुषान् दुष्टान् निगृह्य तरसा शिष्टानखिलांश्चिरेण पालयते स्वस्ति सुहृदे गुणानां भूते घटिकाद्रि भूभुजे भूयात् मृदुलं भवाग्रिपाकात् व्याप्तं गुणतो विशुद्धमहमन्तं भोज्यं समर्पये स्वं भोक्त्रे घटिकाचलस्य सुस्नेहं नित्यश्रिये गुणानां नदये निष्ट्यूत निखिलदोषाय प्रज्ञार्पिता मयैषा भर्ते घटिकाचलस्य भाग्यवशात् पात्रे समाश्रितानां शास्त्रे सत्पुरुष विद्विषां सततं दात्रे सकलफलानां नेत्रे जगतां नमो नृसिंहाय सुमनः समूहभव्यात् शुकमुखसेव्यात् सुशीतलच्छायात् घटिकाद्रितटनिरूढात् कल्पकतः कस्य काञ्चितं न फलम् अविरतहितप्रवृत्तेरापदि सहितादकृत्रिमस्रेसात् मम घटिकाचलबन्धोर्मन्याधन्येन केन किं कार्यं गणकरुणामृतपूरैर्घटिकाचलकृष्णमेघतो जनितैः पापाटवी प्रदग्धा भजते चित्रं भवाम्बुधिः शोषं गोभिः प्रकाशितार्तात् गोप्तुर्घटिकाभिधानवादृदितातान् जागर्तिं सततनिद्रं सवितुर्जगतां मनः सरोजं मे रुष्टेन येन रौद्रो रुग्णो धरणिं जगाम शरभोऽपि गणदुरितदन्तिनोऽस्मात् घटिकाद्रिहरे कथं न बिभ्यति मे अव्याहतप्रचारादवमत मन्त्रौषधा सहस्रा स्यात् पातकमूषकनिनिवहात् पायात् घटिकाद्रिभोगिनः को वा कलितपुरुषात् सातात् घटिका घटितात् सनातनात् धर्मात् किं वा प्रमाद्यतां स्यात् क्षेमं ह्यत्राप्यमुत्र वा पुंसां घनसमयनिर्व्यपेक्षात् घटिकाचलभूमिभर्तुरुद्भूता चालयति कलुषमलिनं काचन करुणा तरङ्गिनी भुवनं सन्निहितशङ्खपद्मात् सर्वसखात् सकलपुण्यजनसेव्यात् घटिकाद्रिराजराजात् का वा न स्यात् समाश्रिता सम्पत् रुजिन विशानलमूर्छा विमुषित चित्तान् भवोरगग्रस्तान् कुर्वीत लब्धसत्तान् को वा घटिकाद्रि गारुडिकतोऽन्यः नित्यानिरस्तदोषात् नियतपदात् पुण्यकीर्तिनश्रवणात् विनतोचिताभिधानात् ब्रह्मण एवाधिगम्यते सकलं शुद्धिमुपजनयत्रोग्यां स्वालोकेनैव चक्षुषो जगतां घटकाद्रिमित्रतोन्यं कलये किल लोकबान्धवं नाहम् अमृतप्रवाह सहजैरालोकैर्मलशीतलैः स्रपिताः विविधान् भवदवदाहान् विजहति घटिकाद्रि विलासितस्य बिन्दोः धर्मोत्तरं द्विपाद्रेः शङ्के घटिकाद्रि मत्पदविवादः केनापकारिणास्मिन् कृष्णमृगस्यास्य नियतसंवासः अमृतार्पणं श्रितानामभिधुर
दुरसनत्वमार्जवं गमने कथमिव च गरुडसख्यं घटिकाचलकृष्णभोगिनो घटते आगस्सु संश्रिता नामनभिज्ञ स्यात्मसाम्प्यदस्याहं नियमेन सेवकः स्यां नित्यं घटिकाद्रि भूमिपालस्य सत्वोत्तरस्य दानं सद्भ्यो घटिकाद्रिभूभृतो युक्तं सुतरां पापरतानां युज्येत कथं सुरद्विषां दानं घटिकाद्रिकामसुरभेः काङ्क्षापद सकलफलदुहो जगतां मातुर्गवां मयि स्यात् वत्सहे बहुलं कथं न वात्सल्यं हन्त न जहत्य मोगामशिषमायुः श्रियं प्रयुञ्जानाः घटिकाचलहरिचन्द्रन पार्श्वमहीनाः सुपावनाहाराः सदमृतफलस्य घटिकाशैलरसालस्य सविदगस्यापि शब्दादिनिम्बसेवां सन्त्यजति न हन्त हृदयकामो मे अमलानुरागसलिलैरभिलाषमलान्यपोद्य सकलानि कुसुमैरहिंसनाद्यैः कुर्यां घटिकाद्रि दैवतस्यार्चां धनदाद्यैरपि न परैः साध्यं सुमहद्विरन्यदानं तत् सुकरेण कृतव्रतः स्यात् तुल्यो घटिकाद्रिभूभृतः को वा जनयत्यवति सकलान् ज्ञापयति च यो हिताहिते शास्त्रात् साम्ये तु तस्य को वा ज्ञानी घटिकाद्रि सर्वजनकस्य दोषाकरे विरागं सूर्यालोके विकास मामोदं पद्माख्यामपि वहतो युक्तं घटिकाद्रिपस्य केसरिता तन्वी मयाद्य लब्ध्वा तपसा विपुलेन भक्तिकन्येयं भजतामव्याभिचारं भावं घटिकाद्रिभर्तरि प्रौढा भास्वती सुरासुरगुरौ भोगिनिवन्दारु सौम्यमन्दारे घटताममायघटिते घटिकाद्रिविधौ कथं ग्रहैः पीडा समवर्तिनि भुवनेशे पुण्यजने पावके जगत्प्राणे श्रीदे शिवेऽपि घटिका शैलहरौ सति किमन्य दिक्पालैः यस्योदयः परातो यस्यालोकेन यात्यगं विलयं काले च बोधयति यो घटिकामित्रोऽत्र को विरागी स्यात् सरसे जागृति घटिका शैलगते सरसि जालये मोहात् विरसेषु चित्तनामा विषयक्षरकेषु विभ्रमति भृङ्गः बिभ्रति सदैव लक्ष्मीं विभ्राम्यति मित्रमण्डले विदुषां घटिकाद्रिसार्वभौमं घटते किं वा न संश्रिताविमतं श्रितघटिकाचलशिखरे स्थिरकरुणापुरनिर्भरे शिशिरे दीव्यन्ति विमलपक्षा दिव्ये कमलालये चिरं हंसाः विहरति बहुगणजाले वीरे घटिकाद्रि कृष्णवर्त्मिनिभे विजहति समस्ततापान् विजयन्ते मृत्युमपि विमोहमहो कनकमय कटकशोभां कलयति घटिका महीभृतो रुचिरे दीप्तिमति कृष्णरत्ने दृष्टे त्रासलवमनुभवेत् को वा सप्तर्षि सेव्यमाने सन्तत सुमनस्कृते सहस्राक्षे रमतां मनोहरो मे राजते घटिकाद्रिरत्न सानुतटे पादस्पर्शन विभावात् पावितभुवने प्रबोधि तात्मगुणे भजति घटिकाद्रिमित्रे भगवति भावं मनसरोजं मे तुष्टेल्पतः सुशीले सुगुणगृहीते सुलक्षणे सुदृढे आरोपितो मदीयो भद्रे घटिकाद्रि दूर्वहे भारः अननुगुणामपि बाणीमगः सन्दोहमन्दमति कलिताम् अङ्गीकरोतु भगवान् आश्रितदोषावलोकनाकल्यः स्वामिन एव कृतिर्मे सूक्तिस्तोषाय तदपि तस्येषा स्वोक्तुमनुवदति बाले सुतरां तातो हि तोषमुपयन्ति भक्तोचितोपयुक्तां भक्त्यां सौम्यवर किङ्करोपह्यताम् अमृतफलावलिमनगां मृदुलामास्वाद्य मृत्युमतियन्ति इति अमृतफलावलिशतकं समाप्तम्।